ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासररसिकां तच्छान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम् श्रीवेङ्कटेशदयितां श्रियं घटकभावतः समाश्रित्य वृषाद्रीश चरणौ शरणं श्रये श्रीमान् शेषगिरीश ते पदयुगे मञ्जीरसम्राजिते सक्तं मानसमस्तु मे तव शुभे जङ्घे सुजान्वञ्चिते रम्भाकान्तिहरोरुकाण्डयुगलीं प्राप्तं कटीं सेवते काञ्चीनूपुरकिङ्किणी परिचितां पीताम्बरालङ्कृताम् नाभीपङ्कजतुन्दबन्धनलसद्दिव्योदरा प्राश्रयम् पद्माकौस्तुभहारमाल्यसुभगां वक्षस्थलीं गाहते सर्वाभीष्टवरप्रदानकटिबन्धाब्जग्रचक्रोज्ज्वलैः हस्तैः श्लिष्टमनल्पभूषणयुतैः कण्ठं समालम्बते मुक्तारत्नविराजिकुण्डललसद्गण्डं सुबिम्बाधरं नासासोऽभिदयार्द्रलोचनयुगं सभ्रूर्ध्वपुण्ड्रोज्ज्वलम् वक्त्रं रत्नललाटिका परिलसत्पालं सतृष्णं पिबत् मौलौ रज्जति माल्यशोभिनी महारत्नाभिषेकोज्ज्वले भूयो वक्त्रमनुप्रसर्पति ततः कण्ठावसक्तं भुजैः श्लिष्टं वक्षसि पद्मया परिचिते लग्नं पुनर्मध्यमौ कक्षूरुद्वयजानुषपवित्रतं जङ्घावसक्तं पदोः प्राप्तं तिष्ठति तत्र गात्र सुषमासक्तं वृषाद्रीशते ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासररसिकां तच्छान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम् श्रीवेङ्कटेशदयितां श्रियं घटकभावतः समाश्रित्य वृषाद्रीश चरणौ शरणं श्रये श्रीमान् शेषगिरीश ते पदयुगे मञ्जीरसम्राजिते सक्तं मानसमस्तु मे तव शुभे जङ्घे सुजान्वञ्चिते रम्भाकान्तिहरोरुकाण्डयुगलीं प्राप्तं कटीं सेवते काञ्चीनूपुरकिङ्किणी परिचितां पीताम्बरालङ्कृताम् नाभीपङ्कजतुन्दबन्धनलसद्दिव्योदरा प्राश्रयम् पद्माकौस्तुभहारमाल्यसुभगां
वक्षस्थलीं गाहते सर्वाभीष्टवरप्रदानकटिबन्धाब्जग्रचक्रोज्ज्वलैः हस्तैः श्लिष्टमनल्पभूषणयुतैः कण्ठं समालम्बते मुक्तारत्नविराजिकुण्डललसद्गण्डं सुबिम्बाधरं नासासोऽभिदयार्द्रलोचनयुगं सभ्रूर्ध्वपुण्ड्रोज्ज्वलम् वक्त्रं रत्नललाटिका परिलसत्पालं सतृष्णं पिबत् मौलौ रज्जति माल्यशोभिनी महारत्नाभिषेकोज्ज्वले भूयो वक्त्रमनुप्रसर्पति ततः कण्ठावसक्तं भुजैः श्लिष्टं वक्षसि पद्मया परिचिते लग्नं पुनर्मध्यमौ कक्षूरुद्वयजानुषपवित्रतं जङ्घावसक्तं पदोः प्राप्तं तिष्ठति तत्र गात्र सुषमासक्तं वृषाद्रीशते ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासररसिकां तच्छान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरं श्रीवेङ्कटेशदयितां श्रियं घटकभावतः समाश्रित्य वृषाद्रीश चरणौ शरणं श्रये श्रीमान् शेषगिरीशते पदयुगे मञ्जीरसंराजिते सक्तं मानसमस्तु मे तव शुभे जङ्घे सुजान्वञ्चिते रम्भाकान्तिहरोरुकाण्डयुगलीं प्राप्तं कटीं सेवते काञ्चीनूपुरकिङ्किणी परिचितां पीताम्बरालङ्कृताम् नाभीपङ्कजतुण्डबन्धनलसद्दिव्योदरा प्राश्रयम् पद्माकौस्तुभहारमाल्यसुभगां वक्षस्थलीं गाहते सर्वाभीष्टवरप्रदानकटिबन्धाब्जग्रचक्रोज्ज्वलैः हस्तैः श्लिष्टमनल्पभूषणयुतैः कण्ठं समालम्बते मुक्तारत्नविराजिकुण्डललसद्गण्डं सुबिम्बाधरं नासासोऽभिदयार्द्रलोचनयुगं सभ्रूर्ध्वपुण्ड्रोज्ज्वलम् वक्त्रं रत्नललाटिका परिलसत्पालं सतृष्णं पिबत् मौलौ रज्जति माल्यशोभिनी महारत्नाभिषेकोज्ज्वले भूयो वक्त्रमनुप्रसर्पति ततः कण्ठावसक्तं भुजैः श्लिष्टं वक्षसि पद्मया परिचिते लग्नं पुनर्मध्यमौ कक्षूरुद्वयजानुषपवित्रतं जङ्घावसक्तं पदोः प्राप्तं तिष्ठति तत्र गात्र सुषमासक्तं वृषाद्रीशते
ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासररसिकां तच्छान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम् श्रीवेङ्कटेशदयितां श्रियं घटकभावतः समाश्रित्य वृषाद्रीश चरणौ शरणं श्रये श्रीमान् शेषगिरीश ते पदयुगे मञ्जीरसम्राजिते सक्तं मानसमस्तु मे तव शुभे जङ्घे सुजान्वञ्चिते रम्भाकान्तिहरोरुकाण्डयुगलीं प्राप्तं कटीं सेवते काञ्चीनूपुरकिङ्किणी परिचितां पीताम्बरालङ्कृताम् नाभीपङ्कजतुन्दबन्धनलसद्दिव्योदरा प्राश्रयम् पद्माकौस्तुभहारमाल्यसुभगां वक्षस्थलीं गाहते सर्वाभीष्टवरप्रदानकटिबन्धाब्जग्रचक्रोज्ज्वलैः हस्तैः श्लिष्टमनल्पभूषणयुतैः कण्ठं समालम्बते मुक्तारत्नविराजिकुण्डललसद्गण्डं सुबिम्बाधरं नासासोऽभिदयार्द्रलोचनयुगं सभ्रूर्ध्वपुण्ड्रोज्ज्वलम् वक्त्रं रत्नललाटिका परिलसत्पालं सतृष्णं पिबत् मौलौ रज्जति माल्यशोभिनी महारत्नाभिषेकोज्ज्वले भूयो वक्त्रमनुप्रसर्पति ततः कण्ठावसक्तं भुजैः श्लिष्टं वक्षसि पद्मया परिचिते लग्नं पुनर्मध्यमौ कक्षूरुद्वयजानुषपवित्रतं जङ्घावसक्तं पदोः प्राप्तं तिष्ठति तत्र गात्र सुषमासक्तं वृषाद्रीशते ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासररसिकां तच्छान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम् श्रीवेङ्कटेशदयितां श्रियं घटकभावतः समाश्रित्य वृषाद्रीश चरणौ शरणं श्रये श्रीमान् शेषगिरीश ते पदयुगे मञ्जीरसम्राजिते सक्तं मानसमस्तु मे तव शुभे जङ्घे सुजान्वञ्चिते रम्भाकान्तिहरोरुकाण्डयुगलीं प्राप्तं कटीं सेवते काञ्चीनूपुरकिङ्किणी परिचितां पीताम्बरालङ्कृताम् नाभीपङ्कजतुन्दबन्धनलसद्दिव्योदरा प्राश्रयम् पद्माकौस्तुभहारमाल्यसुभगां
वक्षस्थलीं गाहते सर्वाभीष्टवरप्रदानकटिबन्धाब्जग्रचक्रोज्ज्वलैः हस्तैः श्लिष्टमनल्पभूषणयुतैः कण्ठं समालम्बते मुक्तारत्नविराजिकुण्डललसद्गण्डं सुबिम्बाधरं नासासोऽभिदयार्द्रलोचनयुगं सभ्रूर्ध्वपुण्ड्रोज्ज्वलम् वक्त्रं रत्नललाटिका परिलसत्पालं सतृष्णं पिबत् मौलौ रज्जति माल्यशोभिनी महारत्नाभिषेकोज्ज्वले भूयो वक्त्रमनुप्रसर्पति ततः कण्ठावसक्तं भुजैः श्लिष्टं वक्षसि पद्मया परिचिते लग्नं पुनर्मध्यमौ कक्षूरुद्वयजानुषपवित्रतं जङ्घावसक्तं पदोः प्राप्तं तिष्ठति तत्र गात्र सुषमासक्तं वृषादृशते इति श्री वेङ्कटेशनिध्यानं सम्पूर्णम्।